अतीव मनोहरं सुंदरं नृत्यमिदं रत्नाकरा धौत पदां हिमालय किरीटिनीं ब्रह्मराजर्षि रत्नाढ्यां वंदे भारत मातरम वंदे भारत मातरम। परम पूज्य स्वामी वर्याणां तथा च आचार्य श्री महाभागानां राष्ट्र सेवा भावं मनसि निधाय गणतंत्र दिवसस्य गौरवं प्रकटितुं समागच्छति अस्मिन् मंचे अंशिका भगिनी जी। गायन्ति देवा किल गीतकानि धन्यास्तु ते भारत भूमि भाग स्वर्गापवर्गा स्पदमार्गभूते भवन्ति भूयः पुरुषासुरत्वात् भवन्ति भूयः पुरुषासुरत्वात्। प्रातस्मरणीयाः अर्चनीयाः वन्दनीयाः वेद वेदांग पारंगताः योग ऋषि नामना विश्वविख्याताः परम पूज्याः स्वामीवर्याः प्रतिक्षणं राष्ट्रहित चिंतकाः आयुर्वेद शिरोमणयः मूर्धन्य विद्वांसः आचार्य श्री महाभागाः मम पुरतो विद्यमानाः सरस्वती समुपासकाः आचार्याः मंचासीनाः राष्ट्रधर्मपरायणाः पूज्याः अतिथिवर्याः अस्मिन् मंडपे समागताः भारत मातुः प्रिय राष्ट्रप्रेमी बांधवाः मम भ्रातरः भगिन्यश्च सर्वेभ्यः सप्तसप्ततितमस्य गणतंत्र दिवसस्य हार्दाः शुभकामनाः। अद्यतनीयः अयं दिव्यरुणोदयः न केवलं कस्याश्चित् तिथेः अंकनम् अपितु तस्य महाक्षणस्य पुनर्जागरणमस्ति यदा भारतेन स्वकीय आत्मगौरवं प्राप्य स्वशासनम् अंगीकृतम्। 50-एकोनविंशतिशततमे वर्षे जनवरी मासस्य 26तमे दिनाङ्के वयं केवलं राजनीतिक संविधानं न स्वीकृतवन्तः अपितु शताब्दिकानां दासतायाः घोरतिमिरं विदीर्य स्वकीयं शासनं स्वयं लेखितुं प्रचण्डं महासङ्कल्पं कृतवन्तः। अयं च गणतन्त्र महोत्सवः तेषां हुतात्मनां पावन स्मृतेः पर्व अस्ति येषां बलिदानेन अस्य राष्ट्रस्य स्वतन्त्रतायाः स्वर्णिम इतिहासः लिखितः। अयं स्वर्णिम इतिहासः लिखितः परन्तु सा स्वतन्त्रता तदैव फलीभूता भविष्यति यदा राष्ट्रं स्वावलम्बी सुदृढं शिक्षा चिकित्सा आर्थिक तथा सांस्कृतिक दृष्ट्या च समृद्धं भविष्यति। राष्ट्रस्य उत्थानाय ऋषीणां या परंपरा आसीत् सा च परंपरा परम पूज्यानां स्वामीवर्याणां तथा च श्रद्धेय आचार्य श्री महाभागानां पुरुषार्थेन पुनर्जीविता संजाता। अस्मिन् संदर्भे अहं वक्तुमिच्छामि यत् ऋषीणां प्रसादात् स योगो विदीप्तः गृहे गेह मार्गेषु नीतो हि येन असाध्यं सुसाध्यं प्रकुर्वन् समन्तात् जगन्मंगलं भारतं संविधास्ये। स्वदेशी व्रतेनाद्य राष्ट्रं समृद्धं विदेशी विकारान् विदीर्य प्रकामं नवोन्मेषयुक्तं च विज्ञानपूर्णं ऋषीणां प्रसादात् स योगो विदीप्तः ऋषीणां प्रसादात् स योगो विदीप्तः। अस्मिन् राष्ट्र निर्माणस्य महायज्ञे अद्य अस्माकं परम पूज्याः स्वामीवर्याः स्वकीय तपसा राष्ट्राय नूतनां दिशां यच्छन्तः सन्ति। यतो हि कतिपय दशकेभ्यः प्राक् योग विद्या केवलं दुर्गम गिरिकन्दरासु योगिनां निगूढा अंतर्यात्रा अस्ति। जनसामान्यस्य मानसपटलात् तु इयं विस्मृता एव आसीत् परन्तु परम पूज्यैः स्वामीवर्यैः एकं कठिनं राष्ट्रव्रतम् अंगीकृतं यत् इयं योगविद्या गिरिकन्दराभ्यः विनिर्गत्य जनकुटीरं यावत् सञ्चरतु इति। गंगायाः पावनतटात् आरब्धा परम पूज्यानाम् इयं योगक्रान्ति यात्रा अद्य सप्तसिन्धुपर्यन्तं देदीप्यमाना विद्यते। विश्वस्य प्रतिकोणे दिग्दिगन्धरेषु प्रकाश्यते। परम पूज्यानां स्वामीवर्याणाम् अखंड प्रचंड तपस्यायाः एव इयं फलश्रुतिः यत् अद्य सम्पूर्णं विश्वं योगमयं दृश्यते। यदि वयं व्यावहारिक दृष्ट्या पश्यामश्चेत् एतत् न केवलं योग परंपरायाः उद्घोषः अपितु
अपितु आधुनिक भारतस्य सांस्कृतिक साम्राज्यस्य जयघोषः अपि अस्ति। अनेन ज्ञायते यत् आधुनिक भारतं न केवलं विश्वस्य बृहदार्थिक शक्तिः अपितु समग्र विश्वस्य आध्यात्मिक महाशक्तिः अपि अस्ति। अद्य पाश्चात्य जगत् स्वकीय विलासी विज्ञानं विहाय भारतस्य शाश्वत ऋषि विज्ञानस्य पुरतः नतमस्तकं वर्तते। गणतंत्र नाम न केवलं शासन व्यवस्था अपितु एषा एका सामूहिकी राष्ट्र चेतना अस्ति या च अस्मान् बोधयति यत् राष्ट्रं न केवलं कश्चित् भूभागः अपितु तत्रत्य नागरिकाणां चरित्रेण कर्तव्यबोधेन च सुसम्पन्नं भवति। वास्तविक स्वतंत्रता तावत् पर्यन्तम् अपूर्णा एव परिगण्यते यावत् वयं मानसिक परतन्त्रतायाः पाशैः बद्धाः स्मः। अतः स्वदेशी इति महामन्त्रेण सह पतञ्जलि योगपीठम् अद्य न केवलं कश्चित् संस्थानम् अपितु भारतस्य आर्थिक सम्प्रभुतायाः जीवन्त विग्रहो जातः। साम्प्रतं परम पूज्यानां स्वामिवर्याणां तथा च श्रद्धेय आचार्य श्री महाभागानाम् अखंड प्रचंड पुरुषार्थः वैज्ञानिक पांडित्यश्च सर्वेषां विश्वासं वर्धयति यत् भारतस्य कल्याणं विदेशी अनुकरणे नास्ति अपितु स्वकीय मूल्यानां संरक्षणे संवर्धने च अस्ति। अद्य पतञ्जलि संस्थानं विश्वस्य विशालतन्त्राणां पुरतः भारतीय सामर्थ्यस्य प्रतीकत्वेन सुदृढः अस्ति। प्रिय बान्धवाः, राष्ट्रस्य सर्वांगीण पुनरुत्थानस्य एषा यात्रा तावत् पर्यन्तम् अपूर्णा यावत् अस्माकं शिक्षा व्यवस्था भारतीय मूल्यैः सह अभिसिञ्चिता न भविष्यति। परम पूज्यानां स्वामिवर्याणां श्रद्धेयानां च मार्गदर्शने भारतीय शिक्षा बोर्ड इत्यस्य स्थापना मैकाले शिक्षा पद्धतेः पूर्ण प्रतिकारः अस्ति। अनेन भारतस्य ज्ञान परंपरायाः पुनरुत्थानं भविष्यति। भारतीय शिक्षा बोर्ड इत्यस्य प्रथमं मुख्योद्देश्यं वेदानाम्, उपनिषदां, दर्शनानां तथा च प्राचीन भारतीय विज्ञानानाम् आधुनिक पाठ्यक्रमैः सह समन्वयः अस्ति। पाश्चात्य मानसिकतां परित्यज्य छात्रेषु भारतीय संस्कृतिः, भाषा, इतिहास विषये गौरवानुभूतिं जनयितुं भारतीय शिक्षा बोर्ड पूर्णरूपेण कटिबद्धः अस्ति। एतत् सर्वं विचिन्त्य वयं वक्तुं शक्नुमः यत् साम्प्रतिकं भारतं न कस्यापि अनुकरणं करोति अपितु विश्वस्य पथप्रदर्शकरूपेण प्रतिष्ठितं वर्तते। आगच्छन्तु वयं सर्वे संकल्पं कृतवन्तः कुर्मः यत् वयं अस्माकं प्रत्येकः कार्यः, प्रत्येकः विचारः, प्रत्येकः निर्णयश्च भारतं परम वैभवशाली राष्ट्रं निर्मातुं भविष्यति इति। वयं सर्वे तादृशं राष्ट्रं निर्मास्यामः यत्र प्रत्येकः नागरिकः स्वस्थः, स्वावलम्बी, राष्ट्रभक्तश्च भवेत्। नमस्ते सदा वत्सले मातृभूमे त्वया हिंदु भूमे सुखं वर्धितोऽहं महामंगले पुण्य भूमे त्वदर्थे पतत्वेशकायो नमस्ते नमस्ते पतत्वेशकायो नमस्ते नमस्ते इति उक्त्वा